इवाकारं वृणीष्वदोहितर्दिवः रात्रिस्तोमन्न जिग्जुषे स्वाहा ॐ आयुष्यं वर्चस्यं एव धक्रभा तेन मां सौर्यत्वचमकारं पूरुषप्रियं स्वाहा आयुर्देवताय इदं सम्राजं च विराजं च भिष्टेर्या च मे अपेदोहासते तमः स्वाहा सानो अद्य यस्या वयन्नितेजामन्न विक्ष्महि वृक्षेण वा सतिं वय स्वाहा विग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निषेगा इवाकारं वृणीष्वदोहितर्दिवः रात्रिस्तोमन्न जिग्जुषे स्वाहा ॐ आयुष्यं वर्चस्यं राजस्पोषमौत्फेदम् इदं हिरण्यं वर्चस्वज्जयित्रायावेशतादिमां स्वाहा ప్రపంచంలో ఏ మూల ఏ క్షణం ఏం జరుగుతుందో వేగంగా తెలుసుకోవడానికి తొలి వెలుగు వాట్సాప్ ఛానల్ ని ఫాలో చేయండి.